ओम श्री गणेशाय नमः। ओम श्री सरस्वत्यै नमः। ओम श्री गुरुभ्यो नमः। समस्त जन कल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं। प्राणान् नमो भगवते पुरुषाय तुभ्यं। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। श्रीमहागणपतये नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। अस्मद्गुरुचरणारविन्दाभ्यां नमः। ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्रीहयग्रीवमूर्तये नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। श्रीमहासरस्वत्यै नमः। उमाकोमलहस्ताब्जसम्भावितललाटकं हिरण्यकुण्डलं वन्दे कुमारं पुष्करस्रजं। वेट्रिवेल् मुरुगनक्क हर हरो हर भूतनाथ सदानन्द सर्वभूतदयापर रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः। स्वामिये शरणमय्यप्पा कोमलङ्कूशनं वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। सायंकाले वनान्ते कुसुमितसमये सैकते चन्द्रिकायां त्रैलोक्याकर्षणाङ्गं सुरवरगणिका मोहनापाङ्गमूर्तिम् सेव्यं शृङ्गारभावैः नवरसभरितैः गोपकन्या सहस्रैः वन्देऽहं रासकेलीरतमतिसुभगं पश्य गोपालकृष्णम्। आनीलश्लक्ष्णकेशञ्ज्वलितमकरसत्कुण्डलं मन्दहासस्यन्दाद्रङ्गौस्तुभः श्रीपरिगतवनमालोरुहाराभिरामम्। श्रीवत्साङ्गं सुबाहं मृदुलसदुदरं काञ्चनच्छायचेलम् चारुस्निग्धोरुमम्भोरुहललितपदं भावयेऽहं भवन्तम्। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द। मोक्षाभिसारमय भागवताख्यदध्नो नारायणीय नवनीतमहो गृहीत्वा मायामयौघपरितप्त जनाय योगात् नारायणावनिसुराय नमोऽस्तु तस्मै। गंगा गीता च गायत्रपि च तुलसिका गोपिका चन्दनं तत् सालग्रामाभिपूजा परपुरुष तथैकादशी नाम वर्णाः एतान्यष्टाप्ययत्नान्यपि कलिसमये त्वत्प्रसाद प्रवृद्ध्या क्षिप्रं मुक्तिप्रदानीत्यभिददृशयस्तेषु मां सज्जयेथाः। हरये नमः। गोपिका जीवन स्मरण गोविंद गोविंद। श्री पोन्नु गुरुवायूरप्पने शरणं आनंद चिन्मयने शरणं चोटानिकर भगवती अम्मये शरणं नारायण अखिल गुरो भगवन् नमस्ते।
सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम् एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलभ्ये यदन्यात् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम् एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः सत्त्वं यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतैन्द्रियैस्तेव पुरिति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वात् यदच्छादितपरसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलि सुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोलासतुल्यं खलु विमलतनौ सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरस्ति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिमविभवा कुण्ठवैकुण्ठरूपम् तत्से प्रत्यग्रधारा धरललितकला यावलीकेलिकारं लावण्यस्यैकसारै सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मी निःशङ्कलीला निलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुतर भवखेदावहा जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मध्याभिजाने नो चे जीवा कथं वा मधुरतरमिदं त्वद्वपुश्चित्रसाग्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां बोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितान् अभ्यर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रन्तं शक्रवाटी द्रुममभिलषति व्यर्थमर्थिर्व्रजोऽयम् कारुण्यात् काममन्यन् ददति खलु परे स्वात्मदस्त्वं विशेषादैश्वर्यादीशतेन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतना स्फीतभाग्यास्त्वं चात्मा रामये वेद्यतुलगुणगणा धारशौरे नमस्ते ऐश्वर्यां शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अंगा सदा श्रीरखिल विदसि न क्वापि ते संगवार्ता तद्वाता गारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि सूर्यस्पर्धि किरीटमूर्ध्वतिलक प्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमाद्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभम् वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारिपङ्केरुहां काञ्चित् काञ्चन काञ्चिलाञ्छित
काञ्चित् काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरा लम्बिनीमालम्बे विमलाम्बुजद्युतिपदाम् मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकम् पुष्णाति विष्णो विभो तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्याबत कष्टमच्युत विभो वद्रूपमानोज्ञक प्रेम स्थैर्यमयाद चापलबलाच्चापल्यवातोदभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरे यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनास्तेष्वेषा वसति स्थिरैव दयितः प्रस्तावदत्तादरा एवं भूतमनोज्ञता नवसुधा निष्यन्द सन्दोहनम् वद्रूपः परचित्रसायनमयं चेतो हरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्ककम् व्यासिञ्चत्यपि शीतबाष्पविसरैरानन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयाधृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निःश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभ निष्कामन्नियतस्वधर्मचरणै यत्कर्म योगाभिधम् तद्दूरेत्यफलं यदौपनिषदज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान्याचर्य निर्यन्मला बोधे भक्तिपथे धवाप्युचिततामायान्ति किं तावता क्लिष्ट्वा तर्कपथे परं तव वपुर्ब्रह्माख्यमन्ये पुनश्चित्ताद्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ती विमलप्रबोधपदवीमक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्यै विभो सैवास्तु मे त्वत्पद प्रेम प्रौढिरसाद्रता द्रुततरं वातालयाधीश्वर पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरु दयाम् भवत्पादाम्भोज स्मरण रसिको नाम निवहान् अहं गायन् कुहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृतां मदीये यक्लेशौघप्रशमन दशा नाम कियती न के लोकेऽस्मिन् न निशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयो भवत्पादाम्भोज स्मरण विरजो नारदमुखाः चरन्ति शस्वैरं सतत परिनिर्भात परचित् सदानन्दाद्वैत प्रसर परिमग्ना किमपरम् भवद्भक्तिः
सीता भवतु मम सैव प्रशमयेत शेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्यासस्योक्तिस्तव च वचनन्नैगमवचः भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेदखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं विशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मन् धृतरसं भवत्क्षेत्रप्राप्तौ परमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणौ श्रवणमपि ते चारुचरिते प्रभूताधिव्याधिप्रसभचलिते मामकहृदि त्वदीयं तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चद्रोमाञ्चो गलितबहुहर्षाशु निवहो यथा विस्मर्यासं नृपशमपीडा परिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवस्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरदगदभारं प्रशमयन् भवद्भक्तोऽसौ झटिति कुर्मां कंसदमन किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयात् अहं तावद्देव ग्रहीतविविधार्थप्रलपितः पुरः क्लृप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्तिव्यक्तं नतिनुति निषेवा विरचयन् कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया तव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढताधिभिर्यमैराप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत्यास्महे भवदुपासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतो धारये मधिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरादृतामुद्वहेम भवदङ्गित तेन भक्तिरसमन्तरादृतामुद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीमुन्मिषन् मधुरताहृतात्मनाम् सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिण्युः स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युता वारभेमहि च धारणादिकम् इत्थमभ्यसन निर्भरोल्लसत्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजयेतु यः पुनर्मंशुमोक्षुरसिकः क्रमेण वा योगवश्यमनिलौषराश्रयेरुन्नयत्यज सुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नथो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतु मूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थितोत्थमहरालये यदा शेषवक्त्रदहनोष्मनार्ध्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा
तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलय एति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षति पयो महो निलद्यो महत्प्रकृतिसप्तकावृत्तिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयानुच्चरन्तमनिलेश पाहि माम् व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायालयम् नो मृत्युश्च तदामृतं च समभून्नान्हो न रात्रि स्थितिस्तत्रैकस्त्वमशिष्यताः किल परानन्दप्रकाशात्मना कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषान्नैव वदन्त्यसत्त्वमयि भो शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टौ स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत् प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिको भूयस्तैजसतामसाविति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्वश्विनो वह्नीन्द्राच्युतमित्रकान् विधुविधिः श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्तन्वितं तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनस्तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्व्योम ततः ससर्जित विभो स्पर्शन् ततो मारुतं तस्माद्रूपमतो महोत्थ चरसन्तोयं च गन्धं महीम् एवं माधव पूर्वकलनादाद्याद्य धर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथङ् नोषे कुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुतगुणस्तत्त्वान्यमून्या विशंश्चेष्टा शक्तिमुदीर्य तानि घटयन् हैर्यन्यमण्डं व्यथाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपं विराडाह्वयम् साहस्रैकरपादमूर्धनिवहैर्निःशेष जीवात्मको
निर्भातोऽसि मरुत्पुराधिपसमान् त्रायस्व सर्वामयात्। एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलं वदन्ति पादोत्थदेशमपि देवरसातलन्ते गुल्फत्वयं खलु महान्तलमत्पुतात्मन् जङ्घे तलातलमथो सुतलं च जानो किञ्चोरुभागयुगलं वितलातले द्वे शोणीतलं गगनमम्बरमङ्घनाभिर्वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तुपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशव घनास्तव केशपाशाः उल्लासि चिल्लियुगलन्द्रुहिणस्य गेहं पक्ष्मानि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलन्तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोस्तौ तारागणाश्च दशनाश्च समनाश्च दंस्त्रा मायाविलासहसितं स्वसितं समीरो जिह्वा जलं वचनमीश सकुण्ठपङ्क्तिः सिद्धादय स्वरगणौ मुखरन्ध्रमग्निर्देवा पूजास्तनयुगन्तव धर्मदेवः पृष्ठं त्वधर्म इह देव मनस्सुतांशुरव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहावसनन्तु सन्ख्येशे प्रजापतिरसौ वृषणौ च मित्रः श्रोणिस्थलं मृगगणः पदयोर्नखास्ते हष्ट्युस्त्रत सैन्द्रवमुखागमनं तु कालः विप्राधिवर्णभवनं वनदाब्ज पाहु चारुरुयुग्मचरणं करुणाम्बुधेते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलाः नाढ्यः सरित्समुदयस्तरवश्च रोम जीयादिदं वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्म भाजां कर्मावसान समये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनस्तस्योर्ध्वङ्गलु सत्यलोकनिलये जातोऽसि धाता स्वयं यंशं सन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकं यो भूत्स्फीतरजो विकारविकसन्नानासि सृक्षारसः सोऽयं विश्वविसर्गदत्तहृदयस्तं पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत्तं जगतां पते तपतपेत्येवं हि वैहायसीं वाणी मे नमः श्रवश्रुतिसुखां कुर्वंस्तपः प्रेरणा कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षोद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यं वर्षसहस्रमात् ततपसा तेन त्वमाराधितस्तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकर्षात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजा हरिमनिश्यामावदा तद्विषः
नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ति दिव्या जनास्तत्ते धाम निरस्त सर्वशमलं वैकुण्ठरूपं जये नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुकाल्लक्ष्मी स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवं तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितम् भास्वत्कोटिलसत्किरीटकटकाद्या कल्पति प्राकृति श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणङ्कारणम् विश्वेशान्तवरूपमैक्षतविधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशामावृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संभृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैतभवत्स्वरूप परमित्याचष्टतं त्वां भजे आताम्रे चरणे विनम्रमथ तं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरान् तच्चित्तगूढः स्वयं सृष्टौ तं समुदैरयः स भगवन्नुल्लासयोल्लाघता एवन्तावत् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समौ स्वसृष्टैर्नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग् ब्रह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशदब्दमधुना स्वययोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततोऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समीयुस्तदेदमेकार्णवमास विश्वं तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीलान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिम् ततस्त्वदीयादयिनाभिरन्ध्रादुदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानं तदेतदम्भोरुहकुङ्मलन्ते कलेबरात्तोपयथे प्ररूढं बहिर्निरीतं परितस्फुरद्भिः
स्वधामभिर्ध्वान्तमलन्यकृन्तत् सम्भुल्लपात्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिरा विरासीत् स्वयं प्रबुद्ध अखिल वेधराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापित पद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापित पद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापित पद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णो स्थितस्य कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननश्चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजा महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहं कुतस्विदिदमम्बुजं समजनीति चिन्तामगा अमुष्य हि सरोरुह किमपि कारणौ सम्भवेदिति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स योगबलविद्यया समवरूढवान् प्रौढधीः स्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्ग गोमार्गयन् त्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलं मा दधे भवदनुग्रहैकाग्रही शतेन परिवत्सरे दृढसमाधि बन्धोल्लसत् प्रबोध विशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्ट परितुष्टधीर्भुज भोगभागाश्रयम् किरीटमकुटोल्लसत्कटकहार केयूरयुं मणिस्फुरितमेखलं सुपरिपीत पीताम्बरं कलाय कुसुमप्रभं गलतलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितं श्रुतिप्रकरदर्शित प्रचुर वैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दृष्ट्यादृशोः कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मठामिति द्रुहिण वर्णितस्वगुणबम्हिमा पाहि मां गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिल साधनी मयि च भक्तिरुत्कटे उदीर्य गिरमादधा मुदितचेतसंवेदसं शतं कृततपस्ततः स खलु दिव्य संवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपाथसीपातीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथा विधकृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयो क्षितैरीक्षितैः वैकुण्ठवर्धित बलोऽथ भवत्प्रसादादाम्भोजयोनिनिसृजत् किल जीवदेहान्
स्तास्नोनि भूरुहमयानि तथा तिरश्चान् जातं मनुष्यनिवहानपि देवभेदान् मिथ्यागृहास्मि मतिरा कविकोपभीतिर् अज्ञानवृत्तिमिति पञ्चविधौ ससृष्ट्वा उदामता सपदार्थविधानदोनस्तेने त्वदीयचरणस्मरण विशुद्ध्यै तावत् ससर्ज मनसा सनकौ सनन्दं भूय सनातनुमनि च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानस्त्वत्पादभक्तिरसिका जगृहुर्नवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि चहा विरिञ्चे व्याधौ रुरोद किल तेन स रुद्रनामा एकादशाहतया च विभिन्नरूपं रुद्रं विदाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृति रुद्रसङ्गः सम्पूर्यमाण भुवनत्रयभीत चेताः मामा प्रजासृदतपश्चर मङ्गलायेत्याचष्टतं कमलभूर्भुवदीरितात्मा तस्यातसर्गरसिकस्य मरीचिरतिस्तत्राङ्किरः कृतुमुनः पुलयः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवधङ्घ्रिदासः धर्मादिकान् विसृजन्नथ कर्दमञ्च वाणी विधाय विधिरङ्ग च सङ्कुलोऽभूत् त्वद्बोधितैः सकनदक्षमुखैस्तनूजिरुद्बोधितश्च विरराम तमो विमुच्यन् वेदान् पुराणि वहानपि सर्वविद्याः कुर्वन् निजान् गणाश्चतुरानुनोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राम्नुवांस्तव पादाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयौस्त्वं गोविन्दमारुतपुरेश निरुन्ध्यरोगान् क्रमेण सर्गे परिवर्धमाने कदापि दिव्याः सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैः श्रेयसकाननाद्यैरनेकवापी मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्विदृक्षून् भवनं विवीक्षून् द्वास्थौ जयस्ता विजयोऽप्यरुन्धा तेषां च चित्ते पतमापगोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नौ स्तुतिनेमदुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहोरानन्दयन् स्थानाभिराममूर्त्या प्रसादगीर्भिस्तुवतो मुनीन्द्राननन्यनाथावथ पार्षदौ तौ सौरभयोगी भवैस्त्रिभिर्मामुपेतमित्यात्तकृपन्यगादीः त्वदीयभृत्यावथ काश्यपात्तौ सुरारिवीरा उदितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं वृषानिरुन्ध्रान् निजवासनान्धौ तयो हिरण्याक्ष महासुरेन्द्रो रणाय धावन्ननवाप्तवैरी भवत्प्रियांक्ष्मौ सलिले निमज्य चचार गर्वादिनदन् गदावान् ततो जलेशा सदृशं भवन्तं निशम्य बभ्रामगवेषयंस्त्वां भक्तैकदृश्यः सकृपानिधे त्वं निरन्धिरोगान् मरुदालयेश स्वयंभुवो मनुरथो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टा रमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके
कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानौ सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूरम्भो रुहाक्ष तव पादयुगं व्यचिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तात् तद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्दा गोविन्दा अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भथास्त्वम् अभ्रे तथाविधमुदीक्ष भवन्तमुच्चैर्विस्मेरतां विधिरगात् सहसूनुभिः स्वैः कोऽसावचिन्त्य महिमा पितिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थं विचिन्तयति धातरि शैलमात्रस्तद्यो भवन् किल जगर्जित घोर घोरम तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुर्भवन्तम् तस्तोत्र हर्षुलमनाः परिणत्य भूयस्तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्र विधूत रोमा प्रोक्षिप्तवालतिरवाङ्मुख घोर घोणः तूर्ण प्रदीर्ण जलदः परिगूर्ण दक्षिणा स्तोत्रुन्मुनीन् शिशिरयन्नवतेरिथत्वम् अन्तर्जलन्तदनु सङ्कुलनक्र चक्रं भ्राम्यतिमिङ्गिल गलकुलं कलुषोर्मिमालम् आविश्य भीषण रवेण रसातलस्था न कम्पयन् वसुमती मगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशिताञ्जटिति कूटकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधां ददासलीलम् अभ्युत्तरन्नथ धरान् दशनाग्रलग्नमुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूत घोर सलिला जलधेरुदञ्जन् क्रीडावराह वपुरीश्वर पाहि रोगात् हिरण्याक्षं तावद्वरद भवदन्वेषण परं चरन्तं सांवर्ते पयसि निज जङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारद मुनिः शनैरुचे नन्दन् दनुजमपि निन्दंस्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति समुनिना दर्शित पथो भवन्तं सम्प्राप धरणिधर मुद्यन्त मुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैर्दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता मृदविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नत गदो नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे द्रुतममुं निरुन्ध्य सन्ध्यातः प्रथममिति धात्रा जगदीशे गदोन्मर्दे तस्मिंस्तव खलु गदायान्दिति भुवो गदाघातात् भूमौ झटिति पतिताया महः भोः मृदुस्मेरास्यस्त्वं दनुजकुल निर्मूलन चणं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्काल प्रतिम ऋषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलित चक्र प्रहरणात् समारुष्टो मुष्ट्या सखलु विदुदंस्त्वां समतनोत् गलन्माये माया स्त्वयि किल जगन्मोहनकरीः भवच्चक्र ज्योतिष्कणलवनिपातेन विधुते ततो माया चक्रे वितत घनरोषान्ध मनसम् गरिष्ठाभिर्मुष्टि प्रहृतिभिरभिघ्रन्तमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकाय सोऽयं तव चरणपात प्रमथितो गलद्रक्तो वक्त्रादपददृशिभिः श्लाघितहतिः तदा त्वामुद्दाम
समदभर विद्योति हृदया मुनीन्द्रास्सान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारोङ्घ्रौ सृगपि वदने चोदर ईडा गृहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसोऽनिसर्गरम्यं भगवं स्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द स्तुवते पुलकावृताय तस्मै मनुपुत्रीन्दयितान्न वापि पुत्रीः कपिलं च सुत्वं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात् कर्दममागतिप्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावादयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयान समुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्यां कपिलस्त्वमजा यथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मक वायुमन्दिरेश त्वरितं त्वं परिपाहि माङ्गदौघात् मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृदुपरुन्धे भक्तियोगस्तु सक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः प्रकृतिगतगुणौघैर्नाज्यते पूरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः विमलमतिरुपात्तैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कं रुचितुलिततमालो शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैर्मयि सुरसरिदोघ प्रख्यचित्तानुवृत्तिः भवति परमभक्ते सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः
युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मोह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाध्वोपगामी मयि निहितमकामं कर्म क्तूदक्पथार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगलाली इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थो वर्तसे प्रागुदीच्यां परम किमु बहुत्या त्वत्पदाम्भोज भक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधस्त्वभक्तिम् दक्षो विरिञ्च तनयोतमनुस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितुषुष्वधाञ्च स्वाहं हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावं यज्जन्मणि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवसुरौगाः सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द दैत्यों सहस्रकवचं कवचैः परीतं सहस्रवत्सर तपस्समराभिलव्यैः पर्याय निर्मित तपस्समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतौ सलीलम् अन्वाचरन् नुपदिशन् अपि मोक्षधर्मं त्वं भ्रातुमान् भदरिकाश्रम मध्यवात्सीः शक्रोत ते शमतपो बलनिस्सहात्मा दिव्यान् गणा परिवृतं प्रजिघायमारम् कामो वसन्तमलयानिलबन्धुशाली कान्ता कटाक्ष विशिखैर्विकसद्विलासैः विध्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीरुस्त्वयाथ जगदे मृदुहासभाजा भीत्यालमङ्कच वसन्त सुराङ्गना ओ मन्मानसन्त्विजुषद्वमिथ ब्रुवानः त्वं विस्मयेन परितस्तुवतामथैषां प्रदर्शय स्वपरिचारककातराक्षीः सम्मोहनाय मिलिता मदनाद्वयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तान् त्वया च जगुर्हुस्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीं तां दृष्ट्वोर्वशीं तव कथान् च निशम्य शक्रः पर्याकुलो जनि भवन्नि महिमावमर्षात् एवं प्रशान्त रमणीयतरावतार त्वत्तोऽधिको वरद कृष्ण तनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोन्धो नाद्याधृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्ध सभवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतां यमानीत् क्रुद्धे समर्दितमखः स तु कृत्तशीर्षो देव प्रसादित हरादथलब्ध जीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश
उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति भर्तुरनाधृता सा त्वामेव नित्यमगतिः शरणं गताभूत् अङ्के पितुः सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीतिसितोऽधिरोक्षन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूय त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बां सापि स्वकर्म गतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवेशशंस आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारद निवेदित मन्त्रमार्गस्त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन्द्र परिसांस्कृत चित्तवृत्तौ बालस्त्वदर्पित मनः क्रमवर्धितेन निन्ये कठोर तपसा किल पञ्चमासान् तावत् तपोबलनिरुच्छ्वसिते दिगन्ते देवातितस्त्वमुदयत् करुणाद्रचेताः त्वद्रूपचिद्रसनिलीनमते पुरस्तात् आविर्बभूवित विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितन्तं दृग्भ्यां निमग्नमिव रूपरसायनेते तुष्टुषमानमवगम्य कपोलदेशे संस्पृष्टवानसिधरेण तथादरेण तावद्विबोध विमलं प्रणुवन्तमेनम् आभाषतस्त्वमवगम्य तदीयभावं राजन् चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्यूचिषि त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादतराजभारः यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतौ मनुक्त्या शान्त्या प्रसन्न हृदये धनदादुपे तत्त्वद्भक्तिमेव सुदृढामवरोन्महात्मा अन्ते भवत्पुरुषनीत विमानयातः मात्र्या समं ध्रुवपदे मुदितोऽयमास्ते एवं सभृत्य जनपालनलोलधीस्त्वं वातालयाधिपि निरुन्धि ममामयौघान् ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय जातस्य ध्रुवकुल एव तुङ्गकीर्ते रङ्गस्य व्यजनी सुतः सवेन नामा तद्दोष व्यथितमतिस्तराजवर्यस्त्वत्पादे निहितमना वनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्यरूपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्यन्यरोतसीत सम्प्राप्ते हितकथनाय तापसौखे मत्तोऽन्यो भुवनपतिरन् कश्चनेति निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनाय वीनः तन्नाशात् खलजनभीरुकैर्मुनित्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे रक्ताखे परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यात पृथुरिति तापसोपदृष्टैः सूताध्य परिणुत भाविभूरिवीर्यः वीणात्या कबलित सम्पदन् धरित्रीमाक्रान्तान् निज धनुषा समामकार्षीः भूयस्तान् निज कुल मुख्य वत्सयुक्तैः देवाध्यैः समुचित चारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दौ सुरभितनूमधुं हस्तम् आत्मानि यजति मभैस्त्वयि त्रिधामन् आरब्धे शततमवजिवेधयागे स्पर्धालुष सतमख एत्यनीच वेषो
कृत्वा स्वन् तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनो हरन्तं वह्नो तं मुनिवरमण्डले जुहुषो रुत्थाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुमैष्ठा स्वयं स्वम् तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्तं मुनिनिवहो हितानि संसन् अक्षिष्टास्तनकमुखान् मुनीन् पुरस्तात् विज्ञानो स्तनकमुखोदितधानः स्वात्मानौ स्वयमग सॉरी विज्ञानो तन्मुखोदितं दधाना स्वात्मानो स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश तत्परं मे रोगौघं प्रशमैवातगेहवासिन् पृथोस्तु नप्ता पृथुधर्म कर्मठः प्राचीन बर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्पत्करुणाङ्कुरानिव पितुः सिसृक्षा निरतस्य शासनात् भवत्तपस्याभिरतादशापिते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरं तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवं जपन्तस्तममीजलान्तरे भवन्तमासे विशतायुतं समाह भवत्सुखास्वादरसादमीश्रियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषा मतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवदात्मतां ययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसां तावदयाचतामपि त्वमेव कारुण्यभराध्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तान् तनयां महीरुहां तया रमध्वन्दशलक्षवत्सरीं सुतोस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेति न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान्तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधः त्वमीशवातालयनाथ पाहि मां नमः पार्वतीपतये हर हर महादेव। प्रियव्रतस्य प्रियपुत्र भूताताग्निधरा जातिपितो हिनाभिः त्वां दृष्टवानिष्टतमिष्टि मध्ये तवैव तुष्यै कृतयज्ञकर्म अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमध्यमानः स्वयं जनिष्ये अहमिति ब्रुवाणः तिरो ददा बर्हिषि विश्वमूर्ते नाभिप्रियाया मधमेरुदेव्यां त्वमौषतो भूतृषभाभिधानः अलोकसामान्य गुणप्रभाव प्रभाविताशेष जनप्रमोदः बोलो श्री ऋषभदेव भगवान की जय। त्वयि त्रिलोकी भृतराज्य भारं निधाय नाभिस्तगमेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्षकृतातमर्चात्पवर्षणास्मिन् न जना भवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेनद्यदधासु वर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अधोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा नवा भवान् योगिवरा नवान्ये स्वपालयन् भारतवर्षखण्डान्
सैकात्वशीतिस्तव शेषपुत्राः तपोबलात् भूस्फुरभूयमीयुः उक्त्वा सुतेभ्योऽत मुनीन्द्रमध्ये विरक्तिभक्तयन्विदमुक्तिमार्गम् स्वयं गतः पारमहंसवृत्तिम् अधा जडोन्मत्तपिशाचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नां महीमहीनात्मरसाभिलीनः शयुवृतङ्गो मृगकाकचर्यां चिरञ्चरन्नाप्यपरं स्वरूपं तवाहृताङ्गः कुतकाचले त्वं तापान् ममापाकुरुवात नाथ तदा सर्वत्र गोविंद नाम संकीर्तनं गोविंद गोविंद नारायण अखिल गुरु भगवन् नमस्ते। Ashaji, you're on mute. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ श्रीकृष्णार्पणमस्तु Hari Om everyone. So with his Krupa, we have completed our third Parayan and I must show what time we have taken. It's this. So it's excellent. The last which you see above, because I was missing to, so it's actually 20 laps only, but you see 22, but we have taken 1 hour, 4 minutes, which is excellent. So everybody has put their efforts to get this very well. Excellent part, that is no doubt at all. But what was missing is the altars missing. So we have to have that commitment for a Parayan. All have to think that same way. And the reason is when we go ahead and when we are completing, it is not only about the altars. There are various prasadams that come with it. Each time there will be at some point, there will be some Aarti offering and some Naivedyam specific to that Dashaka. So there, and the atmosphere is, and the preparation that we need is like a wedding. So much is needed in a Narayaniam's Akhanda Varayan. With a small lamp, if we cannot commit, one altar we cannot put, then it's very. And if there are some, like when I said the reminder, then you could have, but there were no efforts taken. Barring, of course, Pushpaji, because she is in the clinic, but everybody else are at the comforts of the house. So that commitment, if it is lacking, but many of you have taken. So seeing so many beautiful altars, the heart is melting. That for those who are doing the altars, for them definitely we should have the Parayan and take only those people who can put the altar. But it can't be a blank background. Just to, not the last week, but week before last, when somebody's audios were not clear and all, and I want to chip in for the chanting, but I didn't volunteer because my background was not set up and I was not dressed in a traditional attire that day. I had a blur background, so I didn't chip in and I was putting in the group, please somebody take it over, take it over. I don't know for who's chanting. So if I'm committing like that, and then when I see that the commitment doesn't come, then you feel for what you want to, because there is lot of things needed as we go further. And we need not just the stamina. Now today, after third time, we have got at 1 hour. So 1 hour, 5 minutes, excellent. 1 hour, 4 minutes, in fact, it's excellent. And when we will practice, it will still come. But that small commitment to dress up and come for a Parayan,
that offering, it has to be from our side. You just can't come blank forehead, no lamp, no, it has to, that commitment has to come. Without that, it's very tough. So please hold on to the commitment. We will still go ahead with the parent because there are so many beautiful altars where the heart melts, especially Anika's altar, where it's with the Kona. It's so beautiful, Guru Ayappan, to see Anika's altar. Everybody is altar. Sajeev ji is like shining so bright. And especially Shailaja's Suresh chanting was the first one. Amazing chanting it was. Just loved. There was no there's no up and down in that same flow, her chanting, and it was a first, it was not after. And the altar was also beautiful, the cam also. So great efforts, Indraji. No, she has means the Sanskrit pronunciation, and she has taken effort to come up to that. Everybody, the efforts are amazing. And we need to step up when the guidelines are put in. That means for that much we are committing. If there is no commitment, we say it's okay, then there is a problem out over there. We should not take it lightly. Everybody else have so many other things, right? So when we take out certain time, we have to give ourselves fully for that particular thing only. You should not deviate from that. And some chantings were excellent, and I have put a lap, so I know who has taken how much long time and where. So probably if any more feedbacks, I will definitely give. Next Monday, I'm still over here, so we will have one more session, a regular. Tuesday, we don't have any Parayan or something. I have posted Lakshmi's, who is Lakshmi in that group where you have to join if you want any practice sessions, because June 1. So I've put as the last message at Lakshmi. So you please approach her. She will take, if you need more practice, more attention, more pronunciation clear, or you just want to participate and chant it out, you can use the June month for it. But use the June month, make it a habit then. Okay, Tuesday is kept for Parayan, then do the Parayan of 20 Dashakam, see where the lacking has happened, and you can fit the words in your mouth. Okay. So with this, we end our session for today and join the daily Gita, which is little 2 minutes late, but well done otherwise. Hari Om. Hari Om. Hari Om. Hari Om. Varshaji. Thank you. Thank you so much, Dr. Varsha. Hari Om. Hari Om. Hari Om Varshaji. Thank you. Thank you. Thank you. Hari Om. Thank you. Hari Om. Hari Om. Thank you very much. Hari Om ji. Thank you. Hari Om Varshaji. Hari Om ji. Hari Om. Hari Om.